सदचण्डी सहस्रचण्डी यज्ञानुक्र मणि नित्यकर्म विधायैव प्रायश्चित्तम् समाचरे गणेशम् पूजये दातो स्वस्ति वाचन्न पूर्वकम् मातृणाम् पूजनम् कार्य नाम्नि श्रादमतः परम् चार्य मतिव्रतव्य ब्राह्मणम् गणपत्यकम् सदस्यमुोपद्रष्टारा मृत्युजो वृणुजा तथा प्रवेशैनम् मण्डपश्चा तावदि पुना ततो मण्डा पुजादि गृहाति तथा देवता गृहे ओमम् च पूर्वाङ्गीमिति कथ्ययेत् पूजा श्विष्टम् न आहुत्य बलिः पूर्णाहुतिस्तथा सङ्गस्त्रवादी विमोकान्तम् होम शेषम् क्षमापयेत् पूर्णपात्रादितानाम् च गोदानम् च तथा श्रेयो मण्डपादनादी ये अभिषेको विसर्जनम् विप्रेम्यो दक्षिणा दत्त्वा भोजयेत विधिपूर्वकम् शुभाशिग्रहणम् कुर्या दुत्काराम् क्रमोयम् सदचण्डी सादृचण्डी यज्ञानुक्रमणी यज्ञानुक्रह्मणि